ते रामानुजाय नमः। अस्मद्गुरुभ्यो नमः। श्रीशैलेशादिप्रणतोऽस्मि नित्यं ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रीमद् भागवत महापुराण अंतर्गत दशम स्कन्धको उत्तरार्धमा रहेको वेदस्तुति 87 अध्यायको पूरा मूल पाठ हुँदैछ। ध्यान दिएर भगवानको चिन्तन गर्दै गर्दै श्रवण गरौँ। श्रीमद् भागवत महापुराणं दशम स्कन्ध उत्तरार्धः अथ 87तमोऽध्यायः। परीक्षिदुवाच ब्रह्मन् ब्रह्मण्यनिर्देश्ये निर्गुणे गुणवृत्तयः कथं चरन्ति श्रुतयः साक्षात् सदसतः परे। ब्रह्मन् ब्रह्मण्यनिर्देश्ये निर्गुणे गुणवृत्तयः कथं चरन्ति श्रुतयः साक्षात् सदसतः परे। श्रीशुक उवाच बुद्धीन्द्रियमनः प्राणान् जनानामसृजत् प्रभुः मात्रार्थं च भवार्थं च आत्मने कल्पनाय च सैषा ह्युपनिषद् ब्राह्मी पूर्वेषां पूर्वजैर्धृता श्रद्धया धारयेद् यस्तां क्षेमं गच्छेद किञ्चनः। अत्र ते वर्णयिष्यामि गाथां नारायणान्वितां नारदस्य च संवादं ऋषिर्नारायणस्य च। एकदा नारदो लोकान् पर्यटन् भगवत्प्रियः सनातनं ऋषिं द्रष्टुं ययौ नारायणाश्रमं। यो वै भारतवर्षेऽस्मिन् क्षेमाय स्वस्थये नृणां धर्मज्ञानसमोपेतम् आकल्पादास्थितस्तपः। तत्रोपविष्टं ऋषिभिः कलापग्रामवासिभिः परितं प्रणतो पृच्छद इदमेव कुरुद्वः। तस्मै ह्यवोचत् भगवान् ऋषीणां शृण्वतामिदं यो ब्रह्मवादः पूर्वेषां जनलोकनिवासिनां। श्रीभगवानुवाच स्वायंभुव ब्रह्मसत्रं जनलोके भवत्पुरा ततस्थानां मानसानां मुनीनामूर्ध्वरेतसां। श्वेतद्वीपं गतवती त्वयि द्रष्टुं तदीश्वरं ब्रह्मवादः सुसंवृत्तः श्रुतयो यत्र सेरते तत्र हायमभूत् प्रश्नस्त्वं मां यमनुपृच्छसि। तुल्यश्रुततपः शीलः तुल्यस्वीयारिमध्यमाः अपि चक्रुः प्रवचनम् एकं शुश्रूषवो परे। सनन्दन उवाच स्वसृष्टमिदमापीह शयानं सशक्तिभिः तदन्ते बोधयाञ्चक्रुः तल्लिङ्गैः श्रुतयः परं। यथा शयानं सम्राजं वन्दिनस्तत्पराक्रमैः प्रत्यूषेभ्येत्यसु श्लोकैर्बोधयन्त्यनुजीविनः। श्रुतय ऊचुः जय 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 ह्यजामजितदोषगृहीतगुणां त्वमसि यदात्मना समवरुद्ध समस्तभगः। अगजगदोकसामखिलशक्त्यवबोधकते क्वचिदजयात्मना चरतोऽनुचरेन्निगमः। बृहदुपलब्धमेतदवयन्त्यवशेषतया यत उदयास्तमयौ विकृतेर्मृदिवा विकृतात्। अत ऋषयो ददुस्त्वयि मनोवचनाचरितं कथमयथा भवन्ति भुवि दत्तपदानि नृणाम्। इति तव सूरयस्त्र्यधिपतेऽखिललोकमलक्षपणकथामृताब्धिमवगाह्य तपांसि जहुः। किमुत पुनः स्वधाम विधुता सयकालगुणाः परम भजन्ति ये पदमजस्रसुखानुभवम्।
धृतय इव श्वसन्त्यशुभृतो यदि तेऽनुविधा महदहमादयोण्डमसृजन् यदनुग्रहतः पुरुषविधोऽन्वयोऽत्र चरमोऽन्नमयादिषु यः सदसतः परं त्वमथ यदेष्वशेषमृतम् उदरमुपासते य ऋषिवर्तमसु कुरुपदृशः परिसरपद्धतिं हृदयमारुणयोदहरम् तत उदगादनन्त तव धाम शिरः परमं पुनरिह यत् समेत्य न पतन्ति कृतान्तमुखे स्वकृतविचित्रयोनिषु विसन्निवहेतुतया तरतमतश्च कास्यनलवत् स्वकृतानुकृतिः अथ वितथा स्ववितथं तव धाम समं विरजधियोऽन्वयन्त्यभिविपण्यव एकरसम् स्वकृतपुरे स्वमीश्वबहिरन्तरसंवरणं तव पुरुषं वदन्त्यखिलशक्तिधृतं सकृतम् इति नृगतिं विविच्य कवयो निगमावपनं भवत उपासतेऽङ्घ्रिमभवं भुवि विश्वसितः दुरवगमात्मतत्त्वनिगमाय तवात्ततनोश्चरितमहामृताब्धिपरिवर्तपरिश्रमणः न परिलसन्ति केचिदपवर्गमपीश्वरते चरणसरोजहंसकुलसङ्गविसृष्टगृहा त्वदनुपथं कुलायमिदमात्मसुहृत्प्रियवत् चरति ततोन्मुखे त्वयि हिते प्रिय आत्मनि च नवतरमन्त्यहो असदुपासनयात्महनो यदनुशया भ्रमन्त्युरुभये कुशरीरभृतः निभृतमरुन्मनोक्षदृढयोगयुजो हृदि यन्मुनय उपासते तदरयोऽपि ययुः स्मरणात् स्त्रिय उरगेन्द्रभोगभुजदण्डविषक्तधियो वयमपि ते समः समदृशोऽङ्घ्रिसरोजसुधाः क इह नु वेदवता वरजन्मलयोऽग्रसरं यत उदगादृशिर्यमनुदेवगणा उभये तरहि न सन्न च सदुभयं न च कालजवः किमपि न तत्र शास्त्रमवकृष्य सहित यदा जनिम सतः सतो मृतिमुतात्मनि ये च विदां विपणमृतं स्मरन्त्युपदिशन्ति त आरूपितैः त्रिगुणमयः पुमानिति भिदा यदबोधकृता त्वयि न ततः परत्र स भवेदबोधरसे सदिव मनस्त्रिवृत्त्वयि विभात्य सदा मनुजात सदभिमृशन्त्यशेषमिदमात्मतयात्मविदः न हि विकृतिं त्यजन्ति कनकस्य तदात्मतया स्वकृतमनुप्रविष्टमिदमात्मतया वसितम् तव परिये चरन्त्यखिलसत्त्वनिकेततया त उत पदाक्रमन्त्यविगणय्य शिरोनिर्वृतेः परिवयसे पशूनिव गिरा विबुधानपि तास्त्वयि कृतसौहृदाः खलु पुनन्ति न ये विमुखाः त्वमकर्णः स्वराडखिलकारकशक्तिधरः तव बलिमुद्वहन्ति समदन्त्यजया निमिषाः वरसभुजोऽखिलक्षितिपतेरिव विश्वसृजो विदधति यत्र ये त्वधिकृता भवतश्चकिताः
स्थिरचरजातयः स्युरजयोत्थ निमित्तयुजो विहर उदीक्षया यदि परस्य विमुक्त ततः न हि परमस्य कश्चिदपर न परश्च भवेत् वियत इव पदस्य तव शून्यतुलां दधतः अपरिमृता ध्रुवास्तनुभृत यदि सर्वगतास्तर्हि न शास्यतेति नियमो ध्रुवनेतरथा अजनि च यन्मयं तदविमुच्य नियन्त्री भवेत् सममनुजानतां यदमतं मतदुष्टतया न घटत उद्भव प्रकृतिपुरुषयोरजयोरुभययुजा भवन्त्यशुभृतो जलबुद्बुदवत् त्वयि त इमे ततो विविधनामगुणैः परमे सरित इवार्णवे मधुनि लिल्युरसे सरसाः नृषु तव मायया भ्रमममीष्ववगत्य भृशं त्वयि सुधियो भवे दधति भावमनुप्रभवं कथमनुवर्ततां भवभयं तव यद् भ्रुकुटिः सृजति मुहुस्त्रीणेमिरभवत् शरणेषु भयम् विजितऋषिकवायुभिरदान्तमनस्तुरगं य इह यतन्ति यन्तुमतिलोलमुपायखिदः व्यसनशतान्वितः समवहाय गुरोश्चरणं वणिज इव जसन्त्यकृतकर्णधरा जलधौ स्वजनसुतात्मदारधनधामधरा सुरतैः त्वयि सति किं नृणां श्रयत आत्मनि सर्वरसे इति सदजानतां मिथुनतो रतये चरतां सुखयति कोऽन्यः स्वविहते स्वनिरस्तभगे भुवि पुरुपुण्यतीर्थसदनान्दृशयो विमदास्त उत भवत् पदाम्बुजहृदो घविदङ्घ्रिजलः दधति सकृन्मनस्त्वयि य आत्मनि नित्यसुखे न पुनरुपासते पुरुषसारहरावसथान् सत इदमुत्थितं सदिति चेन्ननु तर्कहतं व्यभिचरति क्व च मृषा न तथो भययुक् व्यवहृतये विकल्प ईशितोऽन्धपरम्परया भ्रमयति भारती त उरुवृत्तिभिरुक्तजडान् न यदिदमग्र आसन भविष्यदत निधनादनुमितमन्तरा त्वयि विभाति मृषैकरसे अत उपमीयते द्रविण जाति विकल्पपतैर्वितथ मनोविलासमृतमित्यभयन्त्यबुधा स यदजया त्वजा मनुषयितगुणश्च जुषन् भजति स्वरूपतान् तदनुमृत्युमपेत भगः त्वमुत जहासितामहिरिव त्वचमात्त भगो महसि महीयश्रेष्ठगुणिते परिमेय भगः यदि न समुद्धरन्ति यतयो हृदि कामजटा दुरधिगमो सतां हृदि गतो स्मृतकण्ठमणिः असुतृपयोगिनामुभयतोऽप्यसुखं भगवन् अनपगतान्तकादनधिरूढपदाद् भवतः त्वदवगमी न वेत्ति भवदुत्थशुभाशुभयोर्गुणविगुणान्वयास्तरैः देहभृतां च गिरः अनुयुगमन्वहं सगुणगीतपरम्परया श्रवणभृतो यतस्त्वमपवर्गगतिर्मनुजैः द्युपतय एव ते न ययुरन्तमनन्ततया त्वमपि यदन्तराण्डनिचया ननु सावरणः ख इव रजांसि भान्ति वयसा सह यच्छ्रुतयः त्वयि फलन्त्यतन् निरसनेन भवन्निधनाः। श्रीभगवानुवाच इत्येतत् ब्रह्मणः पुत्रा आश्रित्यात्मानुशासनं सनन्दनमथा नर्जुः सिद्धा ज्ञात्वात्मनो गतिम् इत्यशेष समाम्नाय
पुराणोपनिषद्रसः समुद्धृतः पूर्वजातैर्व्योमयानैर्महात्मभिः त्वं चैतद्ब्रह्मदायाद श्रद्धयात्मानुशासनं धारयश्चरगां कामं कामानां भर्जनं नृणाम्। श्रीशुक उवाच एवं सऋषिणादिष्टं गृहीत्वा श्रद्धयात्मवान् पूर्णः श्रुतधरो राजन्नाह वीरव्रतो मुनिः। नारद उवाच नमस्तस्मै भगवते कृष्णाय मलकीर्तये यो दत्ते सर्वभूतानामभावायो सतीः कलाः इत्याद्यं ऋषिमानम्य तच्छिष्यास्य महात्मनः ततो गादाश्रवं साक्षात् पितुर्द्वैपायनस्य मे सवाजितो भगवता कृताधनपरिग्रह तस्मै तद्वर्णयामास नारायणमुखात् श्रुतम् इत्येतद्वर्णितं राजन् यन्नः प्रश्नः कृतस्त्वया यथा ब्रह्मण्यनिर्देशे निर्गुणेऽपि मनः सरेत् योऽस्योत्प्रेक्षक आदिमाद्यनिधने यो व्यक्तजीवेश्वरो यः सृष्ट्वेदमनुप्रविश्य ऋषिणा चक्रे पुरसा स्थिताः यं सम्पद्य जहात्यजा मनुष्ये सुप्तः कुलायं यथा तं कैवल्यनिरस्तयोनिमभयं ध्यायेदजस्रं हरिं योऽस्योत्प्रेक्षक आदिमध्यनिधने यो व्यक्तजीवेश्वरो यः सृष्ट्वेदमनुप्रविश्य ऋषिणा चक्रे पुरसा स्थिताः यं सम्पद्य जहात्यजा मनुष्ये सुप्तः कुलायं यथा तं कैवल्यनिरस्तयोनिमभयं ध्यायेदजस्रं हरिम्। जय जयति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे नारद नारायण संवादे वेदस्तुतिर्नाम सप्ताशीतितमोऽध्याय। श्रीहरये नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः।